आरम्भं करोतु महोदय। वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणे विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरि ओम् श्री गुरुभ्यो नमः। हरि ओम्। धन्यवादः महोदय। धन्यवादः। अस्तु। गतकक्षायां वयं बहुव्रीहिसमासस्य आरम्भं कृतवन्तः। कर्मधारय क्षम्यताम्। नमस्ते भानु महोदय। नमस्ते महोदय। अस्तु। राजश्री महोदय, कर्मधारयः इत्युक्ते किम्? कर्मधारयः तत्पुरुषसमासस्य एकः प्रभेदः। उत्तमम्। तत्र पूर्वपदं च उत्तरपदं विशेषविशेषभावेन तिष्ठति। सत्यं। यत्र विशेषविशेषणभावना अस्ति सः प्रायः कर्मधारयः। कस्य पदस्य प्राधान्यमस्ति? कर्मधारयः उत्तरपदस्य प्राधान्यं तत्पुरुषसमासः, अतः उत्तरपदस्य प्राधान्यमस्ति, उत्तरपदार्थस्य प्राधान्यमस्ति। रुक्मिणी महोदय, कर्मधारयस्य प्रभेदाः के? Mahodaya, I have not been able to read anything, Mahodaya. Shamyata. चिन्ता नास्ति। गतकक्षायां वयं किं पठितवन्तः? कस्य विषये पठितवन्तः? उपमानपूर्वपद कर्म विशेषणं विशेषणपूर्वं विशेषणपूर्वपद उत्तरपद विशेषण उत्तरपद। चिन्ता नास्ति, बहु समयम् अभवत्। विशेषणपूर्वपद कर्मधारयः इति पूर्वस्यां कक्षायां वयं पठितवन्तः। पूर्वपदं विशेषणं भवति, उत्तरपदं विशेष्यं भवति। कर्मधारये साधारणतः सर्वदा विशेष्यभावः एव भवति। विशेषणं किं भवति, विशेष्यं किं भवति इति निर्धारणं करोति कर्मधारयस्य प्रभेदः। यत्र पूर्वपदं विशेषणं भवति, उत्तरपदं विशेष्यं भवति, तत्तु विशेषणपूर्वपदकर्मधारयः। यत्र पूर्वपदं विशेषं भवति, उत्तरपदं विशेषणं भवति, तत् विशेषण उत्तरपदकर्मधारयः। द्वयोरपि यदि विशेषणं भवति, उभयपदकर्मधारयः। एवं कदाचित् पूर्वपदम् उपमानं भवति, कदाचित् उपमेयः भवति। तदाधारेण कर्मधारयस्य प्रभेदः निर्दिष्टं भवति। विशेषणपूर्वपदकर्मधारये एकम् उदाहरणं स्वीकुर्मः। नीलम् उत्पलम्। अत्र पूर्वपदं नीलम् अस्ति, तत्तु उत्पलस्य विशेषणम् अस्ति। उत्पलम् इति विशेषं। नीलम् उत्पलं नीलोत्पलं, दीर्घा रज्जुः दीर्घरज्जुः,
उन्नतः वृक्षः उन्नतः वृक्षः उन्नतवृक्षः। स्त्रीलिङ्गे तु पुल्लिङ्गवत् रूपं भवति। यथा दीर्घा रज्जुः, तस्य पुल्लिङ्गवत् रूपं दीर्घ इति भवति। अतः समस्तपदे दीर्घरज्जुः भवति। एवमेव चतुरा नारी, तस्य चतुर नारी भवति। उत्तमा बालिका उत्तम बालिका। सुंदरी नदी सुंदर नदी। एवं। हाँ। विग्रहवाक्ये कर्मधारये विग्रहवाक्यस्य शैली द्वेधा भवति। नीलः मेघः नीलमेघः एकः। द्वितीयः अस्ति प्रथमं विशेषणं वक्तव्यं, तदनन्तरं चकारं योजनीयं, तदनन्तरं तद् एतद् इदम् अदस् शब्दं योजनीयं, तदनन्तरं विशेष्यम्, अन्तिमे चकारः। उदाहरणार्थम् उत्तमबालकः अस्ति चिन्तयतु। समस्तपदं तस्य उत्तमः बालकः इति विग्रहवाक्यम् अस्ति। उत्तमः च सः बालकः च इत्यपि विग्रहवाक्यम् अस्ति। द्वितीयं रूपम् अस्ति। अत्र सः इत्यस्मिन् स्थाने अयं एषः इत्यादि रूपमपि भवितुम् अर्हति। महत् शब्दस्य साधारणतया आत्वम् आगच्छति, अतः महा इति भवति। महान् कविः महाकविः, महती देवी महादेवी, महत् भारतं महाभारतम्। अग्रे गच्छामः। कर्मधारयस्य नवधा प्रभेदाः सन्ति। विशेषणपूर्वपदः वयं दृष्टवन्तः। विशेषण उत्तरपदः, विशेषण उभयपदः, उपमानपूर्वपदः, उपमान उत्तरपदः, अवधारणापूर्वपदः, संभावनापूर्वपदः, मध्यमलोपः, मयूरव्यंसादक व्यंसकादयः। अत्र विशेषण उत्तरपदः, विशेषण उभयपदः, मयूरव्यंसकादयः इति पाठ्यक्रमे नास्ति, कोविदपुस्तके नास्ति। अतः वयं न पठिष्यामः। अद्य उपमानपूर्वपदं कथं भवति इति प्रथमं पश्यामः। तस्मात् पूर्वम् अत्र पश्यन्तु, उपमानपूर्वपदः उपमान उत्तरपदः, द्वयोरपि द्वौ अपि उपमानम् इति अस्ति। उपमानम् इत्युक्ते किम्? वयं दृष्टवन्तः, बहुव्रीहिसमासे अपि दृष्टवन्तः। एकम् अस्तु, शारदा महोदय भवती वदतु। सादृश्यभावं सूचयति, सत्यं। रुक्मिणी महोदय भवती वदतु। The same thing, Mahodaya. I was going to say. अस्तु। सादृशभावम् इत्युक्ते तुलना, यस्य तुलना भवति। उदाहरणं किम्? बहूनि उदाहरणानि सन्ति। नारायणस्य विष्णुसहस्रनामे बहूनि उदाहरणानि सन्ति। रामस्य भवति, कृष्णस्य भवति। नीलमेघश्यामलः or something. अजीवलोचन।
राजीवलोचना सत्यं। सत्यं राजीवे इव लोचना लोचनं लोचने यस्य सः आम्। कमलं कमलस्य आ, आ, बहूनि उपमानानि सन्ति किल। रामस्य कृष्णस्य नारायणस्य देव्याः अपि अस्ति। अस्तु। अत्र राजश्री महोदय भवती पठतु कृपया। उपमा वर्णमानस्य पदार्थस्य अन्येन पदार्थेन सादृश्यवर्णनम् उपमा। अर्थः कः वाक्यस्य? वर्णमानस्य पदार्थस्य अन्येन पदार्थेन सादृश्यवर्णनम्। यत् पदार्थं वयं यत् पदार्थस्य उपरि वयं वक्तुम् इच्छामः तत् पदार्थम् अन्यपदार्थेन अन्यसादृश्यपदार्थेन सह तुलना। उत्तमम्। अत्र पदार्थद्वयमस्ति। प्रथमम् एकं पदमस्ति, तस्य वयं वर्णनं कर्तुम् इच्छामः। तस्य विशेषणं किम् इति वक्तुम् इच्छामः। तस्य वर्णनं बहुविधं कर्तुं शक्नुमः। एकं विधमस्ति अन्यपदार्थेन सह तुलना इति। अतः उपमा इत्युक्ते वर्णमानस्य पदार्थस्य। वर्णमानस्य पदार्थम् इत्युक्ते किम्? यत् पदं विशेष्यमस्ति तत् पदम्। यस्य वयं तुलना कर्तुम् इच्छामः, यस्य वर्णनं कर्तुम् इच्छामः। सादृश्यवर्णनं, सादृश्यम् इत्युक्ते समानं, समानत्वम्। उदाहरणं पठतु। उदाहरणं विष्णोः मुखं चन्द्रः इव सुन्दरमस्ति। अत्र वर्णमानस्य पदार्थं किम्? कस्य वर्णनं कर्तुम् इच्छामः? विष्णोः मुखं। विष्णोः मुखं केन सह तुलना कुर्मः अत्र? चन्द्रः। चन्द्रस्य सह, चन्द्रेण सह तुलना कुर्मः। द्वितीयं पठतु। सज्जनहृदयस्य कुसुमसमानमृदुत्वमस्ति। अत्र वर्णमानस्य पदार्थं किम्? सज्जनानां हृदयं। हृदयं। केन सह तुलना कुर्मः? कुसुमसमानं। कुसुमेन सह तुलना कुर्मः। मृदुत्वम् अस्ति इति। अत्र सौन्दर्यम् इति वदामः। विष्णोः मुखं चन्द्रसमानम् अस्ति इत्युक्ते किम्? श्वेतवर्णम् अस्ति वा, रौण्ड् अस्ति वा, किम् अस्ति? न न न न, सौन्दर्यम् इति चन्द्रस्य सौन्दर्यम् अस्ति, सादृशं विष्णोः मुखस्य सौन्दर्यमपि अस्ति। अवगतम्? एवमेव अत्रापि द्वितीये उदाहरणे सज्जनस्य हृदयमस्ति, कुसुमस्य कुसुमेन सह तुलना कुर्मः। परन्तु कुसुमस्य किं विषयं स्वीकृत्य वयं तुलना कुर्मः? मृदुत्वं। कुसुमस्य वर्णः अस्ति, सुगन्धः अस्ति, किमपि अन्यमपि अस्ति। तस्य वयं तेन सह वयं तुलना न कुर्मः। अत्र तस्य कुसुमं यथा मृदु भवति तथा एव सज्जनस्य हृदयमपि मृदु भवति।
हा, अग्रे पठतु। उपमायाः चत्वारि अङ्गानि। हा, उपमेयः यस्य तुलना क्रियते अथवा वर्ण्यमानं वस्तु। हा। अत्र टेक्निकल टर्म्स् चत्वारि सन्ति। प्रथमम् अस्ति उपमेयः। उपमेयः इत्युक्ते यस्य तुलना कर्तुम् इच्छामः। हा, अत्र उपमेयः किं? प्रथमे उदाहरणे विष्णोः मुखम्। अथवा मुखं, केवलं मुखं। हा, द्वितीये हृदयं। हृदयं। मुखं सज्जनहृदयं। उपमानम् इति द्वितीयं पदमस्ति। उपमानं येन सह तुलना क्रियते। किमस्ति? केन सह तुलना चन्द्रः। कुर्मः? चन्द्रः चन्द्रः। कुसुमं। कुसुमम्। उत्तमम्। धर्मः समानगुणः। अत्र मुखस्य, विष्णोः मुखस्य चन्द्रस्य समानगुणं किं भवति? What quality are we comparing or equating? सौन्दर्यं। सौन्दर्यं। द्वितीये तृतीये मृदुत्वं। मृदुत्वं। उत्तमं। साधारणः, साधारणधर्मः इत्युक्ते समानगुणः। उपमेय उपमानयोः मध्ये किं विशेषं विशेषं वयं स्वीकृत्य समानत्वं किं भवति इति पश्यामः। तद् साधारणधर्मः इति उच्यते। अवगतम्? आम् महोदय। चतुर्थमस्ति उपमावाचकं। पठतु महोदय। उपमावाचकं सादृशबोधकः शब्दः। सादृशं बोधयति। एकं पदमस्ति अत्र, एकं पदमस्ति अत्र। किम् अस्ति? इव इव इव। अत्र समान। समान। उत्तमम्। उपमावाचकम् इत्युक्ते सादृशबोधक शब्दः। इव, समान इति अत्र अस्ति। उपमेयः, उपमानं, साधारणधर्मः, उपमावाचकम्। सर्वेभ्यः अवगतं वा? प्रश्न? महोदय, चत्वारि अङ्गानि बहुव्रीहिसमासे अपि उपमावा बहुव्रीहिसमासे अपि सन्ति। एतानि अङ्गानि उपमायाः अङ्गानि। यत्र कुत्रापि उपमायाः वयं प्रयोगं कुर्मः तत्र दृश्यते। This is a common concept for upama. So whether we use it in bahuvrihi or karmadharaya or alankara or somewhere else, all this concept remains the same. इदानीं द्वितीयप्रभेदः, कर्मधारयस्य द्वितीयप्रभेदं पश्यामः। रुक्मिणी महोदय, भवती पठतु। महोदय, बृहत् करोतुं शक्नोति वा? क्षम्यतां, न अवगतम्। No, the words I can't read. Can you make it bigger, please? No, just this one I can read, but the next ones I'm having trouble. I don't know how to make it bigger. Okay, I'll try. Maybe I can do it myself. I don't know. I'll see. Okay. Upamana purva पठतु। उपमान पूर्वपद कर्मधारयः उपमानवाची सुबन्तं सामान्यवचनैः सुबन्तैः समस्यते।
उपमान सुबन्तं यत् पदं यत् सुबन्तम् उपमानम् अपि अस्ति तत् पदं उपमानवचनैः विशेषणस्य विशेष सुबन्तपद पद पद पदेन सह समस्यते। न अत्र सामान्यवचनम् इति एकः टेक्निकल् टर्म् अस्ति। अग्रे पठतु। उपमानानि सामान्यवचनैरेव समस्यते। ओके ओके these are common objects, right? I mean अग्रे पठतु, अवगच्छतु। उपमानोपमेययोः साधारणधर्मः सामान्यम्। इदानीं वदतु प्रथमवाक्यस्य। ओके सामान्यवचनैः सुबन्तैः समस्यते। सामान्य quality, whatever it is. सामान्य धर्मः। So एकं पदार्थं किं भवेत् समासे? समासे पदार्थद्वयम् आवश्यकं किल? एकं पदार्थं किं भवेत्? that is सुबन्तं। सर्वदा सुबन्तमेव। कीदृशं सुबन्तम्? उपमानम्। द्वितीयं पदार्थं किं भवेत्? साधारणधर्मः। अतः उपमानं साधारणधर्मः। उपमानम् इत्युक्ते येन सह तुलना। चन्द्रः कुसुमम् इति साधारणधर्मः सौन्दर्यं मृदुत्वम् इत्यादि। पूर्वपदम् उपमानं भवति, उत्तरपदं साधारणधर्मः भवति। उदाहरणं पठतु अत्र। मेघश्यामः मेघः इव श्यामः। अत्र उपमानं मेघः, साधारणधर्मः श्यामः। श्याम मेघः इत्युक्ते मेघः क्लौड्स् क्लौड् अस्ति। अत्र श्याम इत्युक्ते श्यामः इस् ब्लैक कलर or dark. So जल संपूर्ण मेघः। जलसम्पूर्ण मेघः। अतः श्यामः इत्युक्ते तस्य डार्क्नेस् आङ्ग्लभाषया। मेघः इव श्यामः, मेघश्यामः इत्युक्ते यथा मेघस्य वर्णः अस्ति सादृशं वर्णः श्यामस्य वर्णः। डार्क् लैक् ए क्लौड् इत्यर्थः। हौ डार्क् इस् इट्? इट्स् डार्क् लैक् ए क्लौड् इत्यर्थः। द्वितीयं पठतु, द्वितीयं वाक्यम् अत्र। मेघः इव रामः अशुद्धम्। किमर्थम् अशुद्धम्? समानत्वं तत्र न दृश्यते। रामः इति साधारणधर्मः नास्ति अत्र। अत्र कलर् हौ डार्क् इस् इट्? इट्स् एस् डार्क् एस् ए क्लौड् इति वक्तुं शक्नुमः। तत्र हौ राम इस् सम्थिङ्ग्, किं तस्य किमपि अर्थं नास्ति। अतः मेघरामः इति अशुद्धमस्ति। मेघश्यामः इति मेघः इव श्यामः। अवगतं वा? अवगतम्। सर्वेभ्यः अवगतं वा? अस्ति। उदाहरणं पठतु। मातुः
हृदयं कुसुमकोमलम् हाँ, अं, एतत् कुसुम विग्रहवाक्यं दृष्ट्वा तस्य विग्रहं वदतु, प्रयत्नं करोतु। ओके कुसुमस्य कोमलम् इव मातुः हृदयम् वाक्यस्य अर्थं सत्यं, परन्तु अत्र समस्तपदमस्ति कुसुमकोमलं। कुसुमस्य कुसुम कोमलम् अत्र मेघश्यामः अस्ति, मेघः इव श्यामः। ओके सो कुसुमस्य कोमलम् इव कोमलम् इव हृदयम् अन्ये कोऽपि प्रयत्नं कर्तुम् इच्छति वा? कुसुमम् इव कुसुमम् इव कोमलम् कोमलम् इव कुसुमम् कुसुमम् इव कोमलम् कुसुमम् इव कोमलम्। कोमलम् अत्र साधारणधर्मः अस्ति कोमलं, मृदुत्वं। कस्य साधारणधर्मः अस्ति? कयोः? हृदयस्य कुसुमस्य कुसुमस्य कोमलत्वम् अस्ति साधारणधर्मः। उपमानं किम् अस्ति? कुसुमं। With what are we doing the comparison? We are comparing the mother's heart with a flower. What quality is common between the two? Komalatvam. What is that we are comparing with? Kusumam. Atah kusuma komalam kusumam iva komalam iti vigrahavakyam. एतत् प्रयत्नं करोतु रुक्मिणी महोदय। वज्रकठोरं वाक्यं मा वद सो वज्रस्य कठोरम् इव वाक्यं न मा वद न you're complicated. मेघश्यामः मेघः इव श्यामः, कुसुमकोमलं कुसुमम् इव कोमलं, वज्रकठोरं ओके वज्रकठोरम् इव वाक्यं मा वदतु सत्यं सत्यं वज्रम् इव कठोरम् इति Oh my विग्रहः। God, I'm so sorry. I'm so sorry. चिन्ता नास्ति। उपमानं प्लस इव प्लस साधारणधर्मः। वज्रम् इव कठोरम् इदानीं प्रयत्नं करोतु। ओके सरस्वत्याः शाटिका दुग्ध धवलं भवति सरस्वत्याः शाटिका दुग्धम् इव धवलं भवति दुग्धम् इव धवलम्। उपमानं प्लस इव प्लस साधारणधर्मः। धवलम् इत्युक्ते किम् धवलम् इत्युक्ते कोऽपि वदतु। वैट् कलर् वैट् श्वेतः श्वेतवर्णः श्वेतवर्णः। So as white as milk इत्यर्थः। सरस्वती's saree is as white as milk. अवगतं वा सर्वेभ्यः? So the प्रथमं प्रथमे the समास दुग्धधवलम् इति समासं you have to break. Okay, I got it. अस्तु महोदय सर्वेपि पदाः एकमेव लिङ्गे भवति वा? दुग्धं धवलम् अपि नपुंसकलिङ्गं वा? न एवं न। अत्र पश्यतु मुखं मुखं नपुंसकलिङ्गम् अस्ति किल? चन्द्रः पुल्लिङ्गः। साधारणधर्मः क्षम्यताम् एकक्षणम्। उपमानं साधारणधर्मः। उपमानं चन्द्रः सौन्दर्यं। चन्द्रः इति पुल्लिङ्ग, सौन्दर्यं सुन्दरम् इति नपुंसकम्। सो एकमेव लिङ्गं भवेत् इति न। अस्तु
साधारणतया पश्यतु आम्, पुरुषस्य मुखं स्त्रियाः मुखमपि चन्द्रस्य आम्, इव भवति इति वदामः. So it need not be the same linga. Abhya Parantu, the final quality that we are comparing should be the same. Should it be the same as the upameyam? Satyam. Okay. अत्र पश्यतु. पुनः पृच्छतु. So see, Visheshana Visheshya Bhavaha Asti Tatra. So Tataha Sundaram Mukham, both should be at the Samana Lingamev. साधारणतया परन्तु सर्वदा येन सह तुलना कुर्मः तस्य त्रिषु लिङ्गेषु रूपं भवति इति न वक्तुं शक्नुमः. Right? Chandraha, Lakshmi is also. No, but Chandraha is not the actual Upama. Chandrasya Saundaryam is the Upama, right? The Saundaryam is the Upama. Iti Padaha is the Sadharana dharma. Yeah, okay. Agre agre pashyamaha avagat. Sharada Mahoday. उपमान पूर्वपद कर्मधारय विग्रहवाक्यं वदतु. हिमालय प्रान्ते शैलोत्थ्रदा वृक्षाः सन्ति. शैलोन्नताः वृक्षाः सन्ति. शैलोन्नताः वृक्षाः सन्ति. शैली means dirgham. No. Unnata means dirgham. Unnata vrikshaha. Shailonata इत्युक्ते कोऽपि जानाति वा शैलोन्नताः? शैला इव उन्नताः. शैलाः इव उन्नताः. No. Not the meaning. Artham किम्? Tall trees, like mountain like tall trees. Oh, right. Tall like like a mountain. Like a mountain. ते उन्नताः. शैलाः इव उन्नताः. शैलाः इव उन्नताः. वृक्षाः. शैलाः च ते उन्नताः वृक्षाः. अत्र पश्यन्तु, वृक्षाः इति अस्ति बहुवचने, अतः अत्र शैलोन्नताः इत्यपि बहुवचने भवति. So vachanam has to match. We'll look at the linga also. Rohini Mahoday. Namaste Mahoday. Krishnasya varnaka ganashyamah. अत्र घनाः इत्युक्ते किम्? Tamas
डार्क्नेस् श्यामः इति डार्क्नेस् अस्ति। मेघः मेघः, घनः इत्युक्ते मेघः। सो गणक इव श्यामः घनः इव श्यामः, डार्क लाइक ए क्लाउड। मधुमती महोदय। नवनीतमृदुलं हृदयम् नवनीतम् इव मृदुलं हृदयम् नवनीतम् इव मृदुलम्। राजश्री महोदय। हिमशीतलं हिमा हिमा हिमाव हिमः प्रायः हिमः इव शीतलं हिमम् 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 इव शीतलम् हिमम् इव शीतलम्। हिमम् इव शीतलम्। कोऽपि वाक्यं रचयतु हिमशीतलम् उपयुज्य। हिमशीतलं वातावरणं वयं न सोढुं शक्नुमः। उत्तमम् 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 अस्ति। I couldn't come up with a vakyam, easy vakyam. So I good. don't know, Mahut. I'm not sure if it's correct, the vibhakti. So I think you're trying to say we don't enjoy very cold weather, something like that. We can't tolerate. Tolerate. Satyam. Aham yojayami. तत् वाक्यम् अत्र योजयामि अनन्तरम् अत्र विग्रहवाक्यं so you can look at it in a different way. So mountain like tallness, अत्र उन्नताः साधारणधर्मः, mountain like tallness, cloud like darkness, butter like tenderness, ice like coldness evam. So tallness, darkness, tenderness, coldness, एतत् सर्वं साधारणधर्मः, आङ्ग्लभाषायाम् अपि अस्ति. So उपमानम् and साधारणधर्मः, अत्र उपमानं पूर्वपदं भवति. प्रश्नाः सन्ति वा अत्र? मधुमती महोदय। प्रश्नः नास्ति महोदय सः हिमशीतलं जलं पिबति साधु वा Why not? He drinks ice cold water. सः हिमशीत वदतु. हिमशीतलं jalam is very straightforward. It's not like Megha-shyama. Not sure if that was right. राजश्री महोदय, भवत्याः वाक्यं किम्? वयं हिमशीतलं वातावरणं न सोढुं शक्नुमः. महोदय सः हिमशीतलं सः without saha, if you say himashitalam jalam arogyam nasti. Something like that. That is also fine. This is also fine.
अत्र पश्यतु हिमशीतलं वातावरणं हिमशीतलं जलम् ice cold water, nothing wrong with that. Mahodaya, just an observation. If atra all the examples Bhavan Darshitavan, if we reverse it, Unnata Shaila Shyama Ghanaha or Mridula Navanitam will become the first type of karma there, Vishesha Visheshana. Visheshana Visheshana. Mrudula Navanitam. Like Sheetala Himam, Mridula Navanitam. It will become the other karmadhari. Because the quantity comes first. Like here it is the other way around. So Sheetala Himam va? Mrudu Navanitam. And say Unnata Shaila. Unnata. So that is what we learned the last time, right? Visheshanam and Visheshanam. Nilaha Meghaha Visheshanam Prathamam Agacchati. परन्तु अत्र उन्नतः इति विशेषणं नास्ति, साधारणधर्मः अस्ति. I'm just saying, like, just an observation. In case we reverse it, it becomes the other one. If we say Unnata Shaila, it will become Purvapada Karmadhare. Sheetalam. Unnata Shaila. Shailaha. So the Unnatam, it's a tall. Unnataha Vrukshah. Satyam. Satyam. Unnataha Vrukshah. Unnata Vrukshah. Uttamam. Uttamam. Satyam. But can you say Unnata Shailaha without Vrikshaha? So no, if we just change it this way, then you're not talking about something, right? सत्यं तत्र वृक्षस्य विषये वयं न वदामः, शैलस्य विषये एव वदामः. शैलस्य औन्नत्यम् इति वदामः. टाल्नेस्, टाल् मौण्टेन् इति वदामः. अहम् उन्नत. There it is. Oh, sorry, Madhya. Sorry, go ahead. Sorry. वदतु वदतु. अत्र Shailaha can be Unnataha or it can be short. But you can't say Vridulam Navanitam. I mean, that is the quality of Navanitam. Or Sheetalam Himam. I mean, the moment you say Himam, it is Sheetalam. So, I mean, there the Vrikshaha comes there. So you kind of, that appears correct. Here, the quality itself, I mean, you cannot say, even Ghana Iva Shyamaha, I'm not too sure, but Navanitam, Mridulam, even Navanitam doesn't sound well at all if you were to reverse it. And Sheetalam Iva Himam also. Atra pashyatu Whereas the first two are. अस्मिन् वाक्ये वदतु. No, Mahodaya. Madhumati Mahodaya, I was just mentioning that it will not sound right if we say Iva, but the last week, I think Mahodaya taught us this Visheshana Purvapada Samastapadam. There, if we say Unnata Vrikshaha, it just says the Vigraha Vakyam is just Unnataha Vrikshaha. There's no Iva there. So all I'm saying is that it is just an observation. That if we reverse it, it becomes that samasa. That is all I'm telling. I'm not saying anything else. Got it, Madhya. Got it. My submission is, with Vrikshaha, you can say Unnataha No. Forget Vriksha. I think leave Vriksha. So that's what I was trying to tell. I think Rajashri Mahodaya is correct. So forget about Vriksha. The reason Vriksha is here is because we are talking about the Vrikshas in this particular context, and we are saying these Vrikshas are as tall as the mountains.
But if we reverse, like she is saying, Unnataha Shailaha, then without any reference to Vrikshaha, Unnataha Shailaha means tall mountains. So there we are talking about mountains only. So tall mountains. I like to look at tall mountains. Aham Unnata Shailam Drashtum Ichchamaha. So there, Visheshana for the Shailaha is Unnataha, right? So in this Yes. particular example, Vriksha comes, okay, so Ghana Shyamaha, Shyama Ghanaha, Atra Vaktum Shaknumaha va? No, not everywhere. I think the other two I could, so I was. Mrudula Navanitam. I mean, it's not always, it's just an observation. Astu, astu. Mahodaya, Shyamaganaha Vrishtim brings or something you can say. Shyamaganaha, Shyamaganena Vrishtihi Bhavati. You can say Shyamaganena, dark clouds. Shyamaha Ghanaha. Shyamaganaihi Vrishtihi Bhavati. श्याममेघः किमर्थं न वक्तुं शक्नुमः श्याममेघः so instead of घनः Yeah, you can say Shama Megha because there are white clouds without water. Yes. Correct. Yes, So it's a description of the cloud. Of the cloud, yeah. Here also you see when say Unnata Shailaha, it's the description of the Shailaha. Satyam. Tritiya udaharane. So my point was only that I was just trying to say that in these cases, the description, we have different variations, so there is description. Yeah, we are trying your exercise. Mridulam iva navanitam. Yeah. Mridulam iva navanitam or Sheetalam iva, I mean, Himam iva Sheetalam. In those cases, there is no alternative. It has to be Mridulam Navanitam. Unless you keep the Navanitam in the refrigerator, but that's what I was saying. That's what I was trying to say. If the Navanita has become hardened because you put it in the freezer or the fridge or whatever, tada mrudulam na bhavati kila. But Himam will always be Sheetalam. Sheetalam Himam. चिन्तनीयम् अग्रे अपि उदाहरणानि सन्ति दृष्ट्वा प्रयत्नं कुर्मः का कृतवती हिमशीतलं हू डिड द लास्ट वन अहं कृतवती राजश्री महोदय रुक्मिणी महोदय भवती प्रयत्नं करोतु कुन्दधवलाः दन्ताः कुन्दम् इत्युक्ते शुक्लपुष्प शुक्ल और श्वेतपुष्प धवलम् इत्युक्ते किं धवलम् whiteness. Oh, just whiteness. Kunta Davalaha. No. Shailaha iva unnataha, ghanaha iva shyamaha. Kundam iva Davalaha. Upamanam plus Dantaha. I'm sorry. Kundam iva Davalaha Danta. That's the quality. So let's try the abhyasa. Dhavala kundam. White flower. Vaktum shaknumaha kila. Shweta pushpam, shukla pushpam, shukla kundam, dhavala kundam.
We can say that, right? So Davala Kundam iva Davala Kundaha Kundan iva Dantaha Davala Kundaha iva No, I'm not Dantaha. trying that. I'm trying the previous exercise that we did. Okay. Purva Pada Karmadharya, like Rajesh was trying, right? So Dhavala, Davala Kundaha is it looks legitimate. Madhumati Mahoday. Chandra Sundaram Mukham. Chandraha Iva Sundaram Mukham. Chandraha Iva Sundaram. Sundara Chandraha. It looks correct, right? Rohini Mahoday. Mata Marakata Shyama Madangi Madashalini. Shlokam Janati va? Shamala Dandaka. Shamala Dandaka. Mata Marakata Shyama Madangi Madashalini. Tadanantaram? Kasya shlokam asti? Kalidasasya shlokam. Kada gayati? When he goes to the Kali temple, asking for Vidvatvam, and then Kali appears in front of him and she touches his tongue, and then he says, this is his first kavyam, or not kavyam, shlokam. I forgot. I used to sing this. Puryat Kataksham, Kalyani Kadam. श्लोकस्य अर्थं किम् अस्ति? माणिक्यवीणाम् उपलालयन्ति मदालसां मञ्जुलभाषिणी मञ्जुलवाक्लासां माहेन्द्र नीलज्युदीं कोमलाङ्गी मातङ्गकन्या मनसा स्मरामि. तदनन्तरं माता मरकतश्यामा मातङ्गी मदशालिनी. अस्तु, प्रयत्नं करोतु रोहिणी महोदय. Marakadam Iva Shyama. मरकतम् इत्युक्ते किम्? Precious jewel. Gem. Emerald. Atra emerald iva shama, so dark like a emerald. Parantu emerald green asti kila, haritavarnam asti. If it's very deep, it will be dark. Dark, I see. Mahodaya, is it referring to Shyama also as the name of Kali? Evam. Does it refer to Kali here? Yeah. Shyama Kali. It's dark. Oh, I see. Shama is one of the names of Kali. Makes sense. Also Meenakshi and other deities are in dark green color. Marakata. Dark green, what? Very dark green, yes. Very dark green. Very dark. Closer to black. Meenakshi is Maragata Meenakshi. Maragata Meenakshi. She's called as Maragata Meenakshi. Oh, yeah. Actually, it's the Meenakshi statue in Madurai Meenakshi is said to be in some sort of a very dark green stone. It's green. Yeah. Yeah, it's a very dark green. But they've said that it is made of some gemstone like emerald made of that stone. I don't know what it is. I couldn't tell when I saw. Yes. Madhumati Mahoday, Antimam Karotu. Kushagra Nishita Matihi. Kushagra Nishita Matihi. Na Avagatam Mahodaya.
कुश इत्युक्ते किम्? न जानामि महोदय। कोऽपि जानाति वा कुश इत्युक्ते? Grass on which हाँ, to sit. हाँ, ग्रास। कुशस्य अग्रभागं ओ कुश। कुशा। निशिता। Sharp. हाँ, शार्पनेस। Yeah. इदानीं वदतु। कुशा कुशाग्रं इव निशिता मतिः। कुशाग्रम इव निशिता। निशिता अर्थः कः? as sharp as Sharp intellect. the grass, the base of a sharp person. Like you, Not the the base. darbha that we use for Darbha, same. Not the base, the tip. yeah, Very sharp. the tip. Okay, okay. अस्तु, उपमानपूर्वपदम् अवगतं वा? इदानीम् उपमान उत्तरपदं पश्यामः। शारदा महोदय पठतु कृपया। अस्तु, रोहिणी महोदय भवती प्रयत्नं करोतु। उपमान उत्तर कर्मधारयः। उत्तरपद उत्तर पद उत्तरपद कर्मधारयः। उपमेयम् उपमानवचनैः समश्चेत् अर्थः कः? पूर्वपदं किम्? उपमेयम् उपमानपदस्य उच्यते। पूर्वपदं किम्? पूर्वपदं उपमेयम्। उत्तरपदम् उपमानम्। उपमानम्। उपमेयः उपमानम्। यस्य तुलना क्रियते येन सह तुलना क्रियते। पठतु। पुरुषसिंहः राजा प्रचण्डं युद्धं कृतवान्। अत्र उपमेयः पुरुषः अस्ति, येन तुलना वयं कुर्मः। पुरुषस्य तुलना येन सह कुर्मः तत् उपमानं। सिंहेन सह तुलना कुर्मः। पुरुषः सिंहः। वाक्यस्य अर्थं किम्? अर्थः कः? सिंहमिव पुरुषराजा युद्धं कृतवान्। उत्तमं। पुरुषसिंहः। विग्रहवाक्यं पठतु। पुरुषः सिंहः इव। पुरुषः सिंहः इव। साधारणतया अत्र पश्यतु, इव इति मध्ये आगच्छति। उपमानम् इव साधारणधर्मः। अत्र उपमेयः इव उपमेयः उपमानम् इव। साधारणतया संस्कृते पदस्य कुत्रापि पदं कुत्रापि आगन्तुं शक्नोति। सो वी कांट से फॉर एग्जांपल पुरुषः इव सिंहः। अत्र सिंहस्य तुलना नास्ति, पुरुषस्य तुलना अस्ति। सो द ऑर्डर इज इम्पोर्टेंट हियर। उपमेयः उपमानम् एंड देन इव। पुरुषः सिंहः इव, नो चेत् सिंहः इव पुरुषः। So the purusha is like the simha. The simha is not like the purusha. द्वितीयम्
पार्थिवेन्द्रः पार्थिव इन्द्रः I don't understand that Mahoday. पार्थिव इन्द्रः अत्र सन्धि अस्ति वा? पार्थ पार्थ इव इन्द्रः The last part should give you a clue. इन्द्रः Indraha. So इव A plus E, A. इव पार्थ इव Par. पार्थ इव सन्धि विच्छेदं करोतु. पार्थ इव इन्द्रः. No. You already said the second part correctly. Indraha. No, forget Vigraha Vakyam. Just do the Sandhi Vichcheda. Something plus Indraha will give you Parthivendraha. And that Padam has to end in A because A plus E, A. कोऽपि प्रयत्नं करोति वा? पार्थिव इन्द्रः पार्थिव इन्द्रः पार्थिव प्लस इन्द्रः पार्थिवेन्द्रः. कीदृशसन्धिः? गुणसन्धि. इदानीं प्रयत्नं करोतु रोहिणी महोदय. पार्थिव and Indra are the two padas. पार्थिव एतद् दृष्ट्वा प्रयत्नं करोतु. इन्द्रः पार्थिव इन्द्रः पार्थिवः इन्द्रः इव. पार्थिवः इत्युक्ते जानामि महोदय. कोऽपि जानाति वा? अर्जुनः राजा. राजा. कोऽपि राजा अस्ति, सः इन्द्रः इव अस्ति अत्र. सो उपमेयः राजा राजानः तुलना कुर्मः. केन सह तुलना? इन्द्रेण सह तुलना कुर्मः. पार्थिवः इन्द्रः इव, नो चेत् इन्द्रः इव पार्थिवः. रुक्मिणी महोदय. मुखपद्मम्. क्षम्यतां. रोहिणी महोदय अग्रे करोतु. मुखपद्मम्. मुखं पद्मम् इव. मुखं पद्मम् इव. अवगतं वा? आं महोदय. I was confused to say Parthiva. I didn't get it. चिंता नास्ति. I couldn't get that it is a word. So I think we found the first step in the algorithm that Rajashri Mahodaya wants to create. So I think the first step should be Sandhi Vichcheda. Without that, it is hard. And in a samasa, Sandhi is always Nitya. Remember that. So first Sandhi Vichcheda has to be done. Astu. रुक्मिणी महोदय विग्रहवाक्यं वदतु. राजसिंहः राजा सिंहः इव. राजा सिंहः इव. मधुमती महोदय. पंडित पुंडरीक
पण्डितपुण्डरीकः पुण्डरीकः इत्युक्ते श्रेष्ठः। पण्डितश्रेष्ठः श्रेष्ठः पदस्य अर्थः पण्डित पंडितश्रेष्ठः। sorry Madhya, I didn't understand. पदस्य अर्थमस्ति पंडितश्रेष्ठः। श्रेष्ठ पण्डित पुण्डरीकः इव पंडितः पुण्डरीकः इव पंडितः पुण्डरीकः इव। पुण्डरीकः इत्युक्ते Padmam, Kamalam, right? No? Yes. why, Kamalam. why is the pandita being compared with a kamalam? Kamalam is considered the Uttama, the best of flowers. Shreshtatvam. So the Pundari, Mahodaya, Pundarikah or Pundarikam? पुण्डरीकाक्ष इति अपि अस्ति किल? अस्ति, but पुण्डरीकः। अत्र प्रायः कमलं न, प्रायः गजः इति। किमर्थम् इत्युक्ते साधारणतः गजः इट्स् कन्सिडर्ड टू बी दी हाइएस्ट। एकः अन्यः अपि अग्रे उदाहरणमस्ति, कपिकुञ्जरः। So why is the kapi being compared to the kunjara? Kunjara ityukte gajah kila. So intelligence, ah, intellect. so atrapi पुण्डरीकः इति इत्युक्ते गजः। कमलमपि अर्थम् अस्ति, परन्तु अत्र उपमानं गजः इति अस्ति। शारदा महोदय। पुरुषऋषभः पुरुषर्षभ पुरुषऋषभः अत्रापि प्रथमं सन्धि वदतु। ऋषभः एव पुरुषः। पुरुषः ऋषभः इव, ऋषभः इव, नो चेत् ऋषभः इव पुरुषः। अत्रापि प्रथमं सन्धि पुरुष ऋषभः। राजश्री महोदय। करकिसलयम् अर्थः किं? करकिसलयम् कर इत्युक्ते हस्तं। हस्तं। किसलयं न जानामि। Tender shoot. सस्यं। कोऽपि अस्ति, नो चेत् कापि अस्ति, तयाः तस्याः हस्तं सस्यमिव मृदुलमस्ति। करः किसलयम् इव। करः किसलयम् इव। उत्तमम्। कस्य क्रमः? रुक्मिणी महोदय। कपिकुञ्जरः, कपिः कुञ्जरः इव। कपिः कुञ्जरः इव। So as I was saying,
what is the commonness, or why is the Kapi being compared to the Kunjara, same as Pandita Pundarikaha? So an elephant, a Gaja, is considered to be exalted high in many things, intelligence being one of them. So some Kapi is there. He is being compared to the Kunjara. Generally, it is refers to Hanuman. Hanuman, right? Hanuman. Or, yeah, Kapihi. Generally, it refers to Hanuman. Kunjara is Hanuman. Himasti Rajashri Mahoday. Then it becomes Bahuvrihi. Hanuman. Yeah, then it becomes. Then it will become Bahuvrihi. Katham, Correct. Katham. Kapi Kunjaraha. Because Anya Padartha Sujayati. Padartha Suchayati. No. Do the Vigraha Vakya. If it is Bahuvrihi, do the Vigraha Vakya. So it may not. Huh? No, it's not working. If it is Kunjara Kapi, it will be Kunjara Eva Kapi. Yes, at least that. So just because it is Anya Pada, it doesn't make it Bahuvrihi automatically. Rohini Mahoday. Stri Ratnam. Sri Ratnam. Sri Ratnam Iva. Sri Ratnam Iva. Madhumati Mahoday. Vadanarvindam. Vadanam Aravindam. Klesha kaha? There is Akara there, so it's not Vadanam. It cannot be Vadanam Aravindam. So Atra Sandhi Vichedam Pati. Sandhi Vichedam. Vadanam iti Purvapadam. No. Purvapadam Vadanam. No, do the Sandhi Vicheda. Just the Sandhi Vicheda. That's what I'm trying to see. What is the Purvapadam there? Aravindam, I know. Then No, Mahoday, forget Samasa, forget Iva, forget Vigraha Vakya. If I give this Pada to you and say what is the Sandhi Vicheda, how will you break the Sandhi? Savarna Dirgha Sandhi. So what are the components of that? Vadana Aravindam. Vadana Aravinda. So in a Samasa, we take only the Pratipadika, right? So Vadana Aravinda, Vadana Aravinda. Okay. Vadanam Iva Aravindam. Vadanam Aravindam Iva. Vadanam Aravindam Iva. Avagatam va? I forgot the order. Rukmini Mahoday. Purushaha Vyagraha Iva. Purushaha Vyagraha. Astu. Prashnaha santi va, sandehaha santi va. So we are done with Upamana Purvapada and Upamana Uttarapada. Let's do Avadharana Purvapada.
राजश्री महोदय भवती पठतु कृपया। अवधारणा पूर्वपदकर्मधारयः विशेषणं विशेष्येण समस्यते। सर्वदा एकक्षणं क्षम्यतां। सर्वदा this definition applies for कर्मधारयः। विशेषणं विशेष्येन समस्यते. It's just what are the different varieties of विशेषणम् and विशेष्य. Go ahead. अवधारणार्थं द्योतयितुं विग्रहवाक्ये विशेषणात् परम् एवकारः प्रयुज्यते। अर्थः कः? अवधारणार्थम् इत्युक्ते अवगमनार्थम्। So, okay. अवधारणार्थं द्योतयितुं। द्योतयितुम् इत्युक्ते indicate, to indicate. विग्रहवाक्ये विशेषणात् परं, so to indicate this avadharana meaning, the vigraha vakya after the visheshanam, we use this eva, this word called eva. अवधारण रूपम विशेषणम प्लस विशेषम। उदाहरणं पठतु। विद्या धनम, विद्या एव धनम। विद्या एव धनम। So after the visheshanam, like you said, we put the eva and dhanam. वेद संपत्, वेदः एव संपत्। गुरुदेवः, गुरुः एव देवः। गुरुः एव देवः। Now try what is avadharana. अवधारणार्थं द्योतयितुं अवधारण रूपं विशेषणम्। कोऽपि जानाति वा अत्र अवधारणा इत्युक्ते किम् इति? To indicate that that is the only thing. The only one. Certainty. Only one. Certainty. This is certain. Certain. पश्यामः। निर्धारण, निश्चयम्. Somebody said certainty. अत्र किम् अस्ति राजश्री महोदय? अवधारण पदद अर्थः। पदद अर्थः वा? emphasis. Emphasis iti svikuru. So to indicate the emphasis, they put the eva after the visheshana. Astu, it makes sense. Antima. तपोधनं, तपः एव धनं। तपः एव धनं. So the visheshana is here an emphasis. It is not, is it not just, it's more than emphasis. It is the uniqueness. It is only that, nothing else. Right? But here, of course, you have Vidya eva dhanam, Vedaha eva sampat, and Tapaha eva dhanam. But in general, I thought it was to indicate that it's not just emphasis, but say that is the only one thing that is some, अत्र एकम् अन्यमपि विषयम् अस्ति। कोऽपि दृष्टवती वा? कापि दृष्टवती वा? The dhanam, there are different lingas. Vidya is
Srilinga, but Dhanam is Napumsakalinga. साधारणतया विशेषणस्य लिङ्गं समानं भवति Acha. तत्तु अत्र like we are all saying, right, vidya eva dhanam, so there is no other possibility of a different linga for vidya, and dhanam of course is napumsaka. So in such exceptional situations we can have different lingas between the visheshana and the vishesha. We saw this with bahuvrihi also, if you remember. Yeah. मूषिकवाहनः मूषकवाहनः सिंहवाहनः सिंहं सिंहः यस्य वाहनम् अस्ति मूषकः यस्य वाहनम् अस्ति, something like that. वाहनं यस्य सा, सिंहः वाहनं यस्याः सा, मूषकः वाहनं यस्य सः, गणेशः, दुर्गा अस्तु. Vahanaha is Pullinga eva. No. वाहनं नपुंसकलिङ्गम् एव. Yanam. There also Mushakaha and Simha Pullingam, Vahanam Napumsakalingam. So Sadharanataya Visheshana Visheshasya Lingam Samanam, exceptional cases api santi. एतानि सर्वाणि व्योम संस्थायाः अभ्यासमस्ति, तस्मात् स्वीकृतमस्ति एतत् सर्वं. रोहिणी महोदय. ज्ञानाग्निः सर्वकर्माणि तस्मात् कुरुते अर्जुन. कुरुते अर्जुन. अर्थः कः? ज्ञानाग्निः सर्वं भगवान भगवान अर्जुन हे अर्जुन अर्जुन ज्ञानाग्निः all your karma will be कः करोति? ज्ञानाग्निः करोति, भस्मीकृतं करोति. मधुमती महोदय प्रश्न अस्ति वा? नास्ति महोदय. अत्र ज्ञानाग्निः अस्ति, तस्य विग्रहं किम्? ज्ञानम् अग्निः इव. एवं वा? विद्या एव धनं, वेदः एव सम्पत्. रोहिणी महोदय. महोदय ज्ञानम् एव ज्ञानम् एव अग्निः. So there is something that turns all the karmas into bhasma. So what is that? Jnanam. So the Agni, that is Jnanam, only Jnanam will do this. Esha artha. Madhumati Mahoday. कि
कीर्तिश्रिया समृद्धः अयं सज्जनः कीर्तिश्रिया इति समस्तपदम् श्रिया कीर्तिश्रिया समृद्धः कीर्तिः एव श्रिया समृद्धः अयं सज्जनः श्रिया इत्युक्ते महोदय श्रिया इत्युक्ते श्रिया श्रेयस श्रिया सत्यं वा स कोऽपि कीर्तिः श्रिया समृद्धः filled only the kirti is their dhanam. So dhanam, is it called Shriya? Shriya. What is the paryaya padam for dhanam? Is it Shriya? Shriya prayah shreyas api. No, dhanam Shri, dhanam eva. Shri Shriya. Shri. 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 So अत्र श्रिया अस्ति श्री नास्ति कदा श्रिया भवति श्रिया तृतीया विभक्ति इदानीं वदतु कीर्त्या एव श्रिया no. What are the two padas here? Kirtihi Shriya. Why Shriya again? You said Shri, right? Why are you going to Shri? Shri. Oh, yes. So the Pratipadikam is Shri. So Kirtihi eva Shri. Kirtihi eva Shri. Kirtihi eva Shri. But then to make it Shriya, what we have to add some tad. कीर्तिः एव श्रीः तया समृद्धः अयं सज्जनः उत्तमं कीर्तिः एव श्रीः तया so first look if you can do a sandhi vicheda. If there is no sandhi vicheda, look for the purva padam uttara padam. So the uttara padam need not always be in prathama vibhakti. So do the prathama vibhakti and then add the tad uchitam rupam of the tad. That's the common rule. रुक्मिणी महोदय समृद्धः अर्थः कः filled with samruddha okay so his wealth is this kirti okay भगवान भक्ति संपदम अनुग्रहाण प्रथमं पदं पुनः पठतु भगवन् संबोधन प्रथमं भक्ति संपदम अनुग्रहाण भक्ति संपदम भक्तिः एव संपद स्त्रीलिङ्गमस्ति संपदा नो संपदा भक्तिः एव संपदा but sampat only and then thumb or I think sampadam thumb well
Sampath is Strilinga? Sampath, I thought was Napumsakalinga. Strilinga. Yes, Strilinga. Oh. Janaki. Oh. Sampattihi. Oh. Sampad Sampath. is Strilingam asti. Sampad, Sampadau, Sampadaha. Sampad no chet Sampat. So Sampadam. So, so bhakti eva sampad Dvitiya vibhakti for Tad Shabda, right? Strilinga. Strilinga. Tam. Bhakti eva Sampat tam. Tam. Sharada Mahoday. Rajashri Mahoday. Vak banaihi ma prahara. Vak eva banaha taihi. Banaha taihi asti. वाक् बाणेन अस्ति चेत् वाक् एव बाणं तेन अत्र बाणैः अस्ति बाणाः मधुमती महोदय महोदय एकः प्रश्नः why is vag eva, it could be vag iva बाणः अपि वक्तुं शक्यते न वाग् बाणः इव वाक् बाणः इव इव doesn't have to be eva, right? Depends on the meaning. He used only his words as bana. So correct. सन्दर्भोचितं वदतु मधुमती महोदय अवनितलं पुनरवतीर्णा स्यात् संस्कृत गंगाधारा संस्कृत गंगाधारा अवनितलं पुनरवतीर्णा. I didn't understand that. पुनरवतीर्णा स्यात् संस्कृत गंगाधारा. So अवनितलम् इत्युक्ते भूमिः भूमिं पुनः अवतीर्णा इत्युक्ते क्रॉस ओवर अवतारं स्यात् इत्युक्ते if at all, if you want. One more maybe may it संस्कृत गंगाधारा. इदानीम् अर्थं किम् अर्थं वदतु. संस्कृत एव गंगाधारा. That is fine. वाक्यस्य अर्थं to cross over. Not to cross over. Avataram पुनः अवतीर्णम् अन्य कापि वदतु. Cross over the earth, it's only through the dhara of Sanskrit. That's what I said. Cross over. Avatirna is... No. May the Samskrita Ganga
take avataram on the bhumi again, something. That's how I'm reading it. May it flow. May it flow through the earth, through the bhumi To again. the bhumi again. May it spread. At this point, it say may it spread, not Rukmini Mahoday. Only two more. Okay. Katham aham daridrya Narakat. दारिद्र्य नरकात् मुक्तिं प्राप्नुयाम. Okay. कथम अहम दारिद्र्य नरकात् मुक्तिं प्राप्नुयाम. Okay. दारिद्र्यम् एव नरकः तस्मात्. So these are all examples from the Vyoma Kovida course. अस्तु अवगतं वा? महोदय एकः प्रश्नः. संस्कृतम् एव गङ्गाधारा. इट् इस् संस्कृतं गङ्गाधारा इव अवतीर्णा स्यात्. Wouldn't that be better? संस्कृतं गङ्गाधारा इव पुनः अवनितलम् अवतीर्णा स्यात्. Not eva. Gangadhara iva Sanskritam va? Gangadhara is like a Ganga flow. Gangadhara iva Sanskritam va? Is that what you're saying? Yeah. Yeah, like yes, right. It depends on how you want to, what the meaning is. Okay. But here, wouldn't that be more appropriate? I think they are trying to say, may Sanskrit be the only language? I don't know. Maybe. I don't know. Astu. Prathama Mangala Shlokam Kurmaha, Tadanantaram Prashnan Prucham. Karotu, Rukmini. Purnam Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavasishyate. Om Shanti Shanti Shanti. Hari Om Shri Gurubhyo Namaha. Hari Om. Dhanyavadaha. धन्यवादः महोदय.